पुरुषः पादोपस्य विश्वाभूतानि त्रिपादस्यामृतन्दिवे प्रपादो अर्थौ यत्पुरुषः पादोपस्येह भवात् पुनः ततो विस्मन्यत्रामदो साधनानसनेभे तस्मात् विराटजायत विराजोऽधिपुरुषः सजातो चरित्यत तस्याद्धोमिधोमरः यत्पुरुषेण अभिषेकः देवायज्ञमतन्वद तदन्तोऽस्याधीताद्योमुखो ग्रेष्मयध्वत्सरत्तभिः तप्तास्य संवर्धयः तत्सर्वसंरक्षितः देवाय देवचन्दन्मानाः अवद्धन्पुरुषं मधुं तं यज्ञं परिहिषत्रोक्षन्नो पुरुषं जातमकृतः तेन देवायजन्तां दाद्याटे स्त्रिये तस्माद्विज्ञाः सर्वतः सम्भृतं मृतवाद्यम् वसोवस्तावश्चक्रेवा यज्ञानो आरण्यान् ग्राम्यास्त्रिये तस्माद्विज्ञाः सर्वतः अजस्सामानयज्ञरे छन्दागुञ्जयज्ञरे तस्मादो यजस्तस्मादजायन्त तस्मादस्वाजायन्त एकेजो भयाततः गावो हरिज्ञरे तस्मादो तस्माज्ञाता अजामयः यत्पुरुषं यततो कतिधाव्यकल्पयन् मुखङ्गमस्य को बाहु काबूरो पादावच्छेदेन ब्राह्मणो अस्य मुखमङ्गले